इक्ष्वाकुवंश प्रभो रामो नाम जनैश्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वसी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहु कंबुग्रीवो महाहनुः महोरस्को महेश्वासो गूढशत्रुरिन्दमः आजानबाहुः सुशिरासुललाटस्विक्त समविक्रमः समशब्दविक्ताङ्गः स्निग्धवर्णः प्रतापवान् स्मीनवक्षा विशालाक्षो लक्ष्मीवान् समितिञ्जयः धर्मज्ञा सत्यसन्धश्च रामो प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः सुचिर्वस्य समाधिमान् प्रजापतिः समः श्रीमान् धातारिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्धसत्त्वज्ञः स्मृतिमान् प्रतिभानवान्